श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिभिः अनुष्टुप् छन्दः। श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे जप विनियोगः ऋष्यादिन्यासः। श्रीकश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चर देवताये नमः हृदि श्रीशनैश्चर प्रीत्यर्थे जप विनियोगाय नमः सर्वाङ्गे ज्ञानम्। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान्। चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कणौयमानुजः। नासां वैवस्वत पातु मुखं मे भास्करः। सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं। सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिन्द्रः पति पातु मन्दः पातु कटिं तथा। पूर्वमान्तकः पातु यमो जानुयुगं तथा। आदौ मन्दगति पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। तस्य जायते पीडा प्रीतो भवति सूर्यजम्। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयके। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कणौयमानुजः। नासां वैवस्वत पातु मुखं मे भास्करः। सदा स्निग्धकण्ठश्च मे
कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा ऊरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनम् इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा भीतो भवति सूर्यजः जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितां दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कणौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा ऊरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनम् इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा भीतो भवति सूर्यजः जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितां दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कणौ यमानुजः
नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पति पातु मन्दः पातु कटिं तथा ऊरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगति पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनम् इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कणौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पति पातु मन्दः पातु कटिं तथा ऊरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगति पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनम् इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः
पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु गणौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिन्द्रः पतिः पातु मन्दः पातु कटिं तथा पूर्वमान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगति पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वा सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु गणौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिन्द्रः पतिः पातु मन्दः पातु कटिं तथा पूर्वमान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगति पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वा सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम्
शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकमो श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कणायमानुजः नासां वैवस्वत पातु मुखं मे भास्कर सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा पूर्वमान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगति पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजं व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान्नाशयते सदा जन्मलग्नस्थितां दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषय सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकमो श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कणायमानुजः नासां वैवस्वत पातु मुखं मे भास्कर सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा पूर्वमान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगति पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजं व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान्नाशयते सदा जन्मलग्नस्थितां दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषय सर्वे शनिपीडाहरं महत्
कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कणौ-यमानुजः नासां वैवस्वत पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा ऊरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनम् इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कणौ-यमानुजः नासां वैवस्वत पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजं सस्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः पक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा ऊरुममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनम् इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा
जन्मलग्नस्थितां दोषान् सर्वान् नाशयते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्म नारदसंवादे शनिवक्त्रपञ्चकवचं सम्पूर्णम्।